सर्वेभ्यो नमो नमः। सुप्रभातं च। अद्य भारतीये नाट्यशास्त्रे अङ्गाभिनयं नाम नवमे अध्याये संयुगहस्तान् शृणुमः। पताकाभ्यां तु हस्ताभ्यां संश्लेषादञ्जलिस्मृतः देवतानां गुरूणां च मित्राणां चाभिवादने देवतानां शिरस्थस्तु गुरूणामास्य संस्थितः वक्षस्थश्चैव मित्राणां स्त्रीणामनियतो भवेत्। उभाभ्यामपि हस्ताभ्याम् अन्योन्यं पार्श्वसंग्रहात् हस्तः कपोतको नाम कर्म चास्य निबोधत। एष विनयाभ्युपगमे प्रणामकरणे गुरोश्च सम्भाषे शीते भये च कार्यो वक्षस्थः कम्बितस्त्रीभिः। अयमेवाङ्गुलिपरिहृष्यमाणमुक्तस्तु खिन्नवाक्येषु एतावदिति च कार्यो नेदानीं कृत्यमिति चार्थे। अङ्गुल्यो यस्य हस्तस्य ह्यन्योन्यान्तरनिःसृताः कर्कट इति ज्ञेयः करः कर्म च वक्ष्यते। एष मदनाङ्गमर्दे सुप्तोत्थितजृम्भणे बृहद्देहे हनुधारणे च योज्यः शङ्खग्रहणे च तत्त्वज्ञैः। मणिबन्धनविन्यस्तावरालौ स्त्रीप्रयोजितौ उत्तानौ वामपार्श्वस्थौ स्वस्तिकः परिकीर्तितः। स्वस्तिकविच्युतिकरणाद्दिशो खनाखम्बन समुद्राश्च ऋतवो मही तथोच्चं विस्तीर्णं चाभिनेयं स्यात्। कडगः कडके न्यस्तः कडगावर्धमानकः शृङ्गारार्थेषु योक्तव्यः प्रणामकरणे तथा। अराळौ तु विपर्यस्ता उत्तानावूर्ध्वमानतौ उत्सङ्ग इति विज्ञेयः स्पर्शस्य ग्रहणे करः। स निष्पेक्षकृते चैव रोषामर्षकृतेऽपि च निष्पीडितः पुनश्चैव स्त्रीणामीर्ष्याकृते भवेत्। मुकुलं तु यदा हस्तं कपित्थः परिवेष्टयेत् समन्तव्यस्तथा तदा हस्तो निषधो नाम नामतः। संग्रहः परिग्रहौ धारणं च समयश्च सत्यवचनं च संक्षेपः संक्षिप्तं निपीडितेनाभिनेतव्यम्। गृहीत्वा वामहस्तेन कूर्पराभ्यन्तरे भुजं दक्षिणं चापि वामस्य कूर्पराभ्यन्तरे न्यसेत्। स चापि दक्षिणो हस्तस्य मुष्टिकृतो भवेत्। इत्येष निषधो हस्तः कर्म चास्य निबोधत। एतेन धैर्यमदगर्वसौष्ठवौत्सुक्यविक्रमाडोपाः अभिमानावष्टम्भस्तम्भस्थैर्यादयः कार्याः। अंसौ प्रशिथिलौ मुक्तौ पदाकौ प्रलम्बितौ यदा भवेतां करेण सदोळ इति संज्ञितः। सश्रमविषादमूर्छितमदाभिघाते तथैव चावेगे व्याधिप्लुते च शस्त्रक्षिते च कार्योऽभिनययोगः। यस्तु सर्पशिरः प्रोक्तस्तस्याङ्गुलिनिरन्तरः द्वितीयपार्श्वसंश्लिष्टः सत्तु पुष्पपुटस्मृतः। धान्यफलपुष्पसदृशान्यनेन नानाविधानि युक्तानि ग्राह्यान्युपनेयानि च तोयानयनापनयने च। पताकौ तु यदा हस्तावृद्धाङ्गुष्ठावधूमुखौ उपर्युपरि विन्यस्तौ तदासौ मकरः करः। सिंहव्याळद्वीपि प्रदर्शनं नक्रमकरमत्स्यानां ये चान्ये क्रव्यादा अभिनेयास्तीर्थयोगेन। कूर्परां साञ्चितौ हस्तौ यदा सां सर्पशीर्षकौ
गजदन्तः स तु करः कर्म चास्य निबोधत। एष च वधूवराणामुद्वाहे चातिभारयोगे च स्तम्भग्रहणे च तथा शैलशिलोत्पाटने चैव शुगतुण्डौ करौ कृत्वा वक्षस्यभिमुखाञ्जितौ शनेरथो मुखाविद्धौ सोवहित्थैति स्मृतः। दौर्बल्ये निःश्वसिते गात्राणां दर्शने तनुत्वे च उत्कण्ठिते च तज्ञैरभिनययोगस्तु कर्तव्यः। ज्ञेयो वैवर्धमानस्तु हंसपक्षौ पराङ्मुखौ जालावातायनादीनां प्रयोक्तव्यो विखाटने। उक्ता ह्येते द्विविधास्त्वसंयुता संयुताश्च संक्षेपात् अभिनयकरास्तु ये त्विह तेऽन्यत्राप्यर्थतः साध्याः। आकृत्या चेष्टया चिह्नेर्जात्या विज्ञाय वस्तुतः स्वयं वितर्क्य कर्तव्यं हस्ताभिनयं बुधैः। नास्ति कश्चित् हस्तस्तु नाट्येऽर्थोऽभिनयं प्रति यस्य यदृश्यते रूपं बहुशस्तन्मयोदितम्। अन्ये चाप्यर्थसंयुक्ता लौकिका ये करास्त्विह छन्दतस्ते प्रयोक्तव्या रसभावविचेष्टितैः। देशं कालं प्रयोगं चाप्यर्थयुक्तिम् अवीक्ष्य च हस्ता ह्येते प्रयोक्तव्या नृणां स्त्रीणां विशेषतः। सर्वेषामेव हस्तानां यानि कर्माणि सन्ति वै तान्यहं सम्प्रवक्ष्यामि रसभावकृतानि तु। उत्कर्षणं विकर्षणं तथा व्याकर्षणं पुनः परिग्रहो निग्रहश्चाप्याह्वानं तोदनमेव च संश्लेषश्च वियोगश्च रक्षणं मोक्षणं तथा विक्षेपधूनने चैव विसर्गस्तर्जनं तथा छेदनं भेदनं चैव स्फोटनं मोडनं तथा ताडनं चेदि विज्ञेयं तज्ञैः कर्मकरान् प्रति। सर्वे हस्तप्रजाराश्च प्रयोगेषु यथाविधि नेत्रभ्रूमुखरागाद्यैः कर्तव्या व्यञ्जिता बुधैः। करणं कर्मस्थानं प्रजारयुक्तिं क्रियां च समवेक्ष्य हस्ताभिनयः कार्यतज्ञैर्लोकोपचारेण उत्तमानां कराः कार्या ललाटक्षेत्रचारिणः वक्षस्थाश्चैव मध्यानामधमानामधोगताः ज्येष्ठे स्वल्पप्रजारास्युर्मध्ये मध्यविचारिणः अधमेषु प्रकीर्णाश्च हस्ताः कार्या प्रयोक्तृभिः लक्षणव्यञ्जिता हस्ता कार्यस्तुत्तममध्यमैः लोकक्रिया स्वभावेन नीचैरप्यर्थसंश्रयाः अथवान्यादृशं प्राप्य प्रयोगं कालमेव वा विपरीताश्रया हस्ताः प्रयोक्तव्या बुधैर्नरैः। विषण्णे मूर्छिते ह्रीते जुगुप्साशोकपीडिते ग्लाने स्वप्ने विहस्ते च निश्चेष्टे तन्त्रिते जडे व्याधिग्रस्ते जरार्ते च भयार्ते शीतविप्लुते मत्ते प्रमत्ते चोन्मत्ते चिन्तायां तपसि स्थिते हिमवर्षाहते बद्धे वारिणि प्लवसंश्रिते स्वप्नायिते च सम्भ्रान्ते नखसंस्फोटने तथा न हस्ताभिनयः कार्यः सत्त्वसमाश्रयः तथाकारविशेषश्च नानाभावरसान्वितः यत्र व्यग्रावुभौ हस्तौ तत्र दृष्टिविलोकितैः वाजिकाभिनयं कुर्यात्
विरामैरर्थदर्शकैः उत्तानः पार्श्वगश्चैव तथाधोमुख एव च हस्तप्रजारस्त्रिविधो नाट्यनृत्तसमाश्रयः उत्तालोऽधस्तलस्तिर्यक् ऊर्ध्वोऽधोमुख एव च पञ्चप्रजारा हस्तस्य नृत्तनाट्यसमाश्रयाः एवं ज्ञेयः कराह्येते नानाभिनयसंश्रयाः अद ऊर्ध्वं प्रवक्ष्यामि करान् नृत्तसमाश्रयान् वक्षसोष्टाङ्गुलस्थौ तु प्राङ्मुखौ कटकामुखौ समानकूर्परांसौ तु चतुरश्रौ प्रकीर्तितौ हंसपक्षकृतौ हस्तौ व्यावृत्तौ तालवृन्दवत् उद्वृत्ताविति विज्ञेयावथवा तालवृन्दकौ चतुरस्रस्थितौ हस्तौ हंसपक्षकृतौ तथा तिर्यक्स्थितौ चाभिमुखौ ज्ञेयौ तलमुखाविति तावेव मणिबन्धान्ते स्वस्तिकाकृति संस्थितौ स्वस्तिकाविधि विख्यातौ विच्युतौ विप्रकीर्णकौ अलपत्नकसंस्थानावूर्ध्वसौ पद्मकोशकौ अराळकडगाख्यौ वाप्यराळकडगामुखौ भुजांसकूर्पराग्रैस्तु कुडिलावर्तितौ करौ पराङ्मुखतलाविद्धौ ज्ञेयावाविद्धवक्रकौ हस्तौ तु सर्पशिरसौ मध्यमाङ्गुष्टकौ यदा तिर्यक्प्रसारितासौ च तदा सूचीमुखौ स्मृतौ रेजितौ चापि विज्ञेयौ हंसपक्षौ धृतभ्रमौ प्रसारितोत्तानतलौ रेजितावेव संस्थितौ चतुरश्रो भवेद्वामः सव्यहस्तश्च रेजितः विज्ञेयौ नृत्ततत्त्वज्ञैरर्थरेजितसज्ञितौ अञ्जितौ कूर्परांसौ तु त्रिपताकौ करौ कृतौ किञ्चित्तित्यगतावेतौ स्मृता उत्तानवञ्जितौ मणिबन्धनमुक्तौ तु पताकौ पल्लवौ स्मृतौ बाहुशीर्षाद्विनिष्क्रान्तौ नितम्बाविधि कीर्तितौ केशदेशाद्विनिष्क्रान्तौ पारिपार्श्वोत्थितौ तथा विज्ञेयौ केशबन्धौ तु करावाचार्यसम्मतौ तिर्यक्प्रसारितौ चैव पार्श्वसंस्थौ तथैव च लदाख्यौ च तथा ज्ञेयौ नृत्ताभिनयं प्रति समुन्नतो लताहस्तः पार्श्वात् पार्श्वं विलोलितः त्रिपताकोपरः कर्णे करिहस्तः प्रकीर्तितः कडिशीर्षनिविष्टौ द्वौ त्रिपताकौ यदा करौ पक्षवञ्चितकौ हस्तौ तदा ज्ञेयौ प्रयोक्तृभिः तावेवत्तु परावृत्तौ पक्षप्रद्योतकौ स्मृतौ अधोमुखतलाविद्धौ ज्ञेयौ गरुडपक्षकौ हंसपक्षकृतौ हस्तौ व्यावृत्तपरिवर्तितौ तथा प्रसारितभुजौ दण्डपक्षाविति स्मृतौ ऊर्ध्वमण्डलिनौ हस्ता ऊर्ध्वदेशविवर्तनात् तावेव पार्श्वविन्यस्तौ पार्श्वमण्डलिनौ स्मृतौ उद्वेष्टितो भवेदेगो द्वितीयश्चापवेष्टितः भ्रामितावरसः स्थाने शिरोमण्डलिनौ स्मृतौ अलपल्लवकारावुरोर्थभ्रमणक्रमात् पार्श्वार्थतश्च विज्ञेयावुरः पार्श्वार्थमण्डलौ हस्तौ तु मणिबन्धान्ते कुञ्चितावञ्चितौ यदा कडगाख्यौ कृतौ स्यातां मुष्टिकस्वस्तिकौ तदा पद्मकोशौ यदा हस्तौ व्यावृत्तपरिवर्तितौ नलिनीपद्मकोशौ तु तदा ज्ञेयौ प्रयोक्तृभिः करा उद्वेष्टिताग्रौ च प्रविधायालपद्मकौ
ऊर्ध्वप्रसारिता विद्धौ कर्तव्या उल्बणाविति पल्लवौ च शिरोदेशं सम्प्राप्तौ ललितौ स्मृतौ कूर्परस्वस्ति गगतौ लदाख्यौ वनिताविति करणे तु प्रयोक्तव्या नृत्तहस्ता विशेषतः पदार्थाभिनये चैव पदागाद्याः प्रयोक्तृभिः सङ्गरोऽपि भवेत् तेषां प्रयोगार्थवशात् पुनः प्राधान्येन पुनः संज्ञा नाट्ये नृत्ये करेष्विह वियुधा संयुताश्चैव नृत्तहस्ता प्रकीर्तिताः अतः परं प्रवक्ष्यामि करणं हस्तसंश्रयं सर्वेषामेव हस्तानां नाट्यहस्तनिदेशिभिः विज्ञातव्यं प्रयत्नेन करणं तु चतुर्विधम् अधावेष्टितमेकं स्यात् उद्वेष्टितमथा परं व्यावर्तितं तृतीयं तु चतुर्थं परिवर्तितम् आवेष्ट्यन्ते यदाङ्गुल्यस्तर्जन्याद्या यथाक्रमम् अभ्यन्तरेण करणं तदावेष्टितमुच्यते उद्वेष्ट्यन्ते यदाङ्गुल्य तर्जन्याद्या बहिर्मुखं क्रमशः करणं विप्रास्तदुद्वेष्टितमुच्यते व्यावर्त्यन्ते कनिष्ठाद्या अङ्गुल्योऽभ्यन्तरेण तु यथाक्रमेण करणं तद्व्यावर्तितमुच्यते उद्वर्त्यन्ते कनिष्ठाद्या बाह्यतः क्रमशो यदा अङ्गुल्यः करणं विप्रास्तदुक्तं परिवर्तितम् नृत्तोऽभिनययोगे च पाणिभिर्वर्तनाश्रयैः मुखभ्रूनेत्रयुक्तानि करणानि प्रयोजयेत् तिर्यक्तदूर्ध्वसंस्थो ह्यधो मुखश्चाञ्चितोपविद्धस्तु मण्डलगतिस्तथा स्वस्तिकस्य पृष्ठानुसारी च उद्वेष्टितः प्रसारित इत्येते वै स्मृताः प्रकारास्तु बाह्वोरिति करणगता विज्ञेया नर्तकैर्नित्यम् हस्तानां करणविधिर्मया समासेन निगदितो विप्राः अत ऊर्ध्वं व्याख्यास्ये हृदयोदरपार्श्वकर्माणि इति भारतीये नाट्यशास्त्रे अङ्गाभिनयः नाम नवमे अध्याये हस्तानाम् अभिनयः समाप्तः। धन्यवादः।